यजुर्वा दशमे युगे अपामध्यैरतीनां ब्रह्मा भवति सारथि ऋणभोगादिदारिद्र्यापापच्युतपमृत्यवः भजशोकमनस्तापानश्यन्तु मम सर्वदा। श्रीर्वर्चस्वमायुष्यमारोग्यमाविधाच्छोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं सततं वत्सरं दीर्घमायुः शतं जीव शरदो वर्धमानः शतं हेमन्तान् शतमुपशन्तान् शतमिन्द्राग्नी सविता बृहस्पतिः शतायुषा हविषेमं पुनर्दुः। सविता पश्चात् सविता पुरस्तात् सवितोत्तरात्तात् धरात्तात् सविता नः सुवतु सर्वदातिं सविता नो राजतां दीर्घमायुः द्रविणोदा द्रविणसस्तुरस्य द्रविणोदा सदरस्य प्रयुंसत द्रविणोदा वीरवती विसन्नो द्रविणोदा राजत दीर्घमायुः। बलवन्तं प्रभुत्वं त्वमेव राज।